गायत्री स्तवनम् ॐ यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं त्रिव्रमणादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रस्तुतं मानवमुक्तिकोविदम् तं देवदेवं प्रणमामि भर्गं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपम् समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं मूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यद्रिग्यजुःसामसुसंप्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यद्योगिनो योगजुषां च सङ्घा पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनेषु पूजितं ज्योतिष्य कुर्यादिमर्त्यलोके यत्कालकालादिमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचतुर्मुखास्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजां प्रसिद्धम् उत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहर्तेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विश्वो आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथनानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ब्रह्मविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यन्मण्डलं वेदविदस्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथनानुगम्यं तत्सर्ववेदं प्रणमामि दिव्यं पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यम्